ईशे तस्य च नामनि प्रविमलं ज्ञानं तयोरूर्जितम्। प्रेम प्रेम च तत्परेषु विरतिश्च अन्यत्र सर्वत्र च। ईशेक्षा करुणा च यस्य नियता वृत्तिः श्रुतस्यापि यं तं वन्दे नररूपमन्तकरिपुं श्रीवेङ्कटेशं गुरुम्। दक्षिणभारते नामसिद्धान्तक्षेत्रे श्रीधरवेङ्कटेशार्यस्य उन्नतं स्थानं वर्तते। श्रीधरवेङ्कटेशार्यस्य पिता श्रीधरलिङ्गय्या आसीत्। एषः आन्ध्रदेशीयः। मैसूरुराज्ये दिवान् पदवीं निरवहत्। लिङ्गय्या न्यायव्याकरणादिशास्त्रेषु पण्डितः आसीत्। श्रीधरः इति तेषां गृहनाम। इण्टिपेरु इति आन्ध्रभाषायाम् उच्यते किल। श्रीधरवेङ्कटेशार्यः स्वीये शाहेन्द्रविलासकाव्ये स्वपरिचयं ददाति। धीमतः न्यायशास्त्रनिपुणस्य धार्मिकस्य अमृतमयवाक्पटोः लिङ्गय्यस्य सूनुः अहम् इति। श्रीधरवेङ्कटेशार्यः बाल्यवयसि वेदाध्ययनं प्रारभ्य शास्त्रेऽपि पारङ्गतोऽभवत्। तस्य पत्न्याः नाम लक्ष्मीः इति। मैसूरुतः तिरुचिरापल्लिनगरम् आगत्य तत्र उञ्छवृत्त्या जीवनम् अयापयत्। शास्त्राध्ययनेन प्रवचनमार्गेण च भगवद्भक्तिप्रचारकार्ये स मग्नः आसीत्। अहरहस्तस्य कीर्तिः अवर्धत। असूयया केचन जनाः नृपं प्रति गत्वा आक्षिपन्ति यत् श्रीधरवेङ्कटेशार्यः शिवस्यैव भक्तः, शिवनाम एव प्रसारयति इति। तदर्थं राज्ञा काचित् परीक्षा कृता। शिवप्रतिमायाः कृष्णालङ्कारं कृत्वा श्रीकृष्णरूपेण अलङ्कृतां तां देवयात्रायां प्रेषितवान्। श्रीधरार्यस्य गृहात् बहिः यात्रा उपारमत। श्रीधरार्यः गृहात् बहिरागत्य झटिति श्रीकृष्णविषये पद्यम् अवर्षयत्। अस्याः स्तुत्याः नाम श्रीकृष्णद्वादशमञ्जरी इति। एतस्मात् सम्भवात् सर्वे श्रीधरार्यस्य साम्यभावं सम्यगवगतवन्तः। सभायां द्रौपद्यां शुकसृतिभिया तद्रसनया धृता तस्याश्चेलं प्रतनुतदवस्थं विदधति व्यतानि शैलाभं वसनविसरं चाम्बहरतां हियान् गोविन्दाख्ये वदवसनराशिस्तव कुतः। यदा असौ मातृभूतेश्वरस्वामिनः तायुमानवर् इति प्रथिततया तिरुच्चिमलैकोट्टैमन्दिरस्य अधोभागे मन्दिरे प्रधानतया राराज्यमानस्य सन्निधौ अग्रहारे अवसत्। तदा कौचित् वृद्धदम्पती तत्र वसतः स्म। तयोः दीर्घकालतः सन्ततिः नैव आसीत्। तदनन्तरं कश्चित् पुत्रः जातः। प्राप्तोऽपि पुत्रः कथञ्चित् दिवङ्गतः। शोकपीडितौ दम्पती श्रीधरार्यं शरणं गतौ। श्रीधरार्यः पञ्चाक्षरं जपित्वा तारावलीस्तोत्रेण शिवं स्तुतवान्। बालकः पुनः जीवितोऽभवत्। गजमुखशरजन्म प्रेमगाढोपगूढैः नगदुहितुरमन्दानन्दमूलैः अपाङ्गैः अघमखिलमपास्यन् अस्य डिम्भस्य शम्भुः सकलभयनिवृत्तिं साम्बमूर्तिः विधत्ता। एकोजी तञ्जपुर्यां भोसलवंशराज्यं स्थापितवान्। एकोजीराजात् परं तस्य पुत्रः शाहजी तञ्जपुर्यां राज्यपालनम् अकरोत्। यौवनेऽपि सः नीतिमान् धीमान् च आसीत्। शास्त्रे शस्त्रे ललितकलायां च सः विद्यावान् आसीत्। तस्मात् नैके पण्डिताः तञ्जापुरीम् आगतवन्तः। शहजीराजः कावेर्याः दक्षिणे तीरे तिरुविसनल्लूर् ग्रामे शहजीराजपुरम् इति नाम्ना एकं सर्वमान्यग्रामं संस्थाप्य बहूनां पण्डितानां वसतिं तत्र निर्मितवान्। सः ग्रामः काचिद् महती ज्ञानभूमिरभवत्। श्रीधरार्यः अपि तत्रैव अवसत्। राजा तस्य ज्ञानमवगम्य दिवान् पदवीं तस्मै दत्तवान्। शब्दकोशनिर्माणं, षड्दर्शनसङ्ग्रहस्य लेखनम् इत्यादिषु शाहजीराजेन आयोजितासु सामूहिकपाण्डित्यपरियोजनासु श्रीधरार्यः अपि भागम् अवहत्। किन्तु तस्य हृदयं भगवद्विषये एव रमते स्म, न तु राज्यविषये। अतः राज्ञे पत्रं प्रेषितवान्। दिवान् मृतः, भागवतः अन्तः जागरितः इति। राजा भीत्या शीघ्रं तस्य गृहम् आगतवान्। श्रीधरार्यः स्वपरिस्थितिं विवृत्य इतः परं भगवद्विषये एव कालं यापयितुमिच्छामि, राज्यभारः मम मास्तु इत्युक्तवान्। राजा तं नमस्कृत्य पुनः तञ्जापुरीं गतवान्। एकदा तस्मिन् प्रदेशे अनावृष्टिरभवत्। जनाः दुर्भिक्षपीडिताः आसन्। करुणया श्रीधरार्यः कुलीरेशाष्टकेन भगवन्तम् अस्तौत्। पुनस्तत्र वृष्टिरभवत्। श्रीमद्भिरक्षिवलनैः परितः सरोज श्रेणी किरन्नधि हिरण्मयदिव्यडोलं यश्रीधराकलितमाकलयन्मुदा तत् आन्दोलनं स्फुरति नन्दशिशुं तमीडे। श्रीधरार्यस्य मनसि हरिहराभेदभावः एव आसीत्। एकदा गोकुलाष्टम्यां केचन अग्रहारस्थाः तम् आमन्त्रितवन्तः। ते जनाः दाम्भिकाः आसन्। अतः श्रीधरार्यः तत्र गन्तुं नैच्छत्। श्रीधरार्याय वास्तविकी भक्तिरेव रोचते स्म। तस्मात् स्वगृहे एव श्रीमद्भागवतपारायणं तेन कृतम्। तद्दिने सायङ्काले भगवतः उत्सवमूर्तिः मार्गे आगता। आदरार्थं श्रीधरार्योऽपि गृहात् बहिरागतवान्। तं दृष्ट्वा ते अभक्तैः भगवद्दर्शनाय बहिः न आगन्तव्यम् इति अनिन्दन्। श्रीधरार्यः प्रशान्तवाण्या श्रीकृष्ण एव मम भक्तिं जानाति इति प्रत्युत्तरं दत्तवान्। उत्सवमूर्तेः यात्रा अग्रे अगच्छत्। किन्तु कृष्णस्य मूर्तिः तिरोभूत्। तदा ते ब्राह्मणाः स्वदोषम् अवगतवन्तः। श्रीधरार्यस्य गृहं प्रति ते क्षमायाचनार्थं गतवन्तः। गृहे डोलायां श्रीकृष्णस्य मूर्तिः आसीत्। श्रीधरार्यः तत्र ढोलोत्सवं कृत्वा डोलानवरत्नमालिकां गीतवान्। श्रीशम्भो मयि करुणाशिशिरां दृष्टिं दिशन् सुधावृष्टिं सन्तापमपाकुरु मे ये मन्ता परमेश तव दयाया स्यात्। श्रीधरार्यः नितरां शिवभक्तः। प्रतिदिनं नौकया मध्यार्जुनक्षेत्रं गच्छति स्म। कदाचित् कावेर्याम् अतिवृष्ट्या जलप्रवाहः अभवत्। तस्मात् तद्दिने शिवदर्शनं तेन न प्राप्तम्। तेन सः खिन्नोऽभूत्। स्वस्य आर्तिहरणार्थम् ईशम् आर्तिहरस्तोत्रेण स्तौति स्म। तदनन्तरं कश्चित् मध्यार्जुनक्षेत्रमन्दिरार्चकः तस्य गृहम् आगतवान्। अहं मध्यार्जुनक्षेत्रतः आगच्छामि, भवते ईश्वरप्रसादम् आनीतवान् अस्मि, गृह्यताम् इति उक्त्वा प्रसादं समर्प्य गतवान्। श्रीधरार्यस्य सन्तोषो जातः। तदनन्तरं सः चिन्तितवान्, जलप्रवाहकारणाद् नौका न चलत्येव, तर्हि कथम् अयम् अर्चकः आगतवान् स्यात् इति। भगवतो महालिङ्गेश्वरस्य लीला इयम् इति अनन्तरम् एव अवैत्। तदा दयाशतकं रचितवान्। पुराणकाले भगीरथः गङ्गां तपसा अवातारयत्। कलौ श्रीधरार्यः स्वभक्तिमात्रेण गङ्गानदीं स्वगृहम् आनीतवान्। एकदा तस्य पितुः श्राद्धतिथिः आसीत्। स्नानार्थं कावेरीनदीं गतवान् श्रीधरार्यः। मार्गे कश्चित् बुभुक्षया पीडितः नरः दृष्टः। गृहे श्राद्धार्थं यः पाकः कारितः तं तस्मै मनुष्याय दत्तवान्। केचन ब्राह्मणाः श्रीधरार्यस्य कार्यमिदं विदित्वा बहिष्कारार्हं कार्यम् अनेन अद्य कृतम् इति निन्दितवन्तः। तेन तद्दिने श्राद्धभोजनाय केऽपि निमन्त्रिताः ब्राह्मणाः नागच्छन्। श्रीधरार्यः स्वकार्यसमर्थकानि शास्त्रसम्मतप्रमाणानि तेभ्यः दातुं प्रयत्नम् अकरोत्। तैः तानि वचांसि न अङ्गीकृतानि। ते श्राद्धार्थं न आगच्छामः इति उक्त्वा गतवन्तः। श्रीधरार्यः भगवन्तं प्रार्थितवान्। तेन त्रिमूर्तयः एव ब्राह्मणरूपेण आगतवन्तः। तद्दिनस्य श्राद्धं समाप्तम्। आगामिनि श्राद्धेऽपि ब्राह्मणाः न आगच्छामः इति उक्तवन्तः। श्रीधरार्यः धर्मशास्त्रे प्रायश्चित्तम् अस्ति वा इति अपृच्छत्। तदा गङ्गास्नानमेव प्रायश्चित्तं भविष्यति इति उक्तवन्तः। श्रीधरार्यः भक्त्या गङ्गाष्टकस्तोत्रेण प्रार्थितवान्। गङ्गा तस्य गृहस्य कूपात् प्रवहति स्म। ग्रामे सर्वत्र जलप्रवाहोऽभूत्। श्रीधरार्यस्य महत्त्वम् अवगम्य ब्राह्मणाः पुनः तं नमस्कृत्य क्षमाप्रार्थनां कृतवन्तः। तदारभ्य अद्य पर्यन्तं वृश्चिकमासे अमावास्यायां गङ्गाकर्षणोत्सवः तिरुविसनल्लूर् ग्रामे आचर्यते। शम्भो भवन्नाम निरन्तरानुसन्धान भाग्येन भवन्तमेव। यद्येष सर्वत्र तथान्त्यजेद्य पश्यत्यहो कोऽत्र कृतोऽपराधः। महेन्द्रस्वामिनः काञ्चीकामकोटिपीठस्य 59तमाः पीठाधिपतयः आसन्। ते आचार्याः नामसिद्धान्तस्य रामनाममहत्त्वस्य च प्रचारे निरताः महान्तः रामभक्ताः अपि आसन्। श्रीधरार्यस्य आख्याषष्ठिं श्रुत्वा तेषां महान् प्रमोदः जातः। एकदा श्रीधरार्यः आचार्याणां दर्शनार्थम् आगतः। शिवभक्तात् श्रीधरार्यात् रामनाममहत्त्वस्य शुश्रूषा तेषाम् आसीत्। भवता विरचितस्य ग्रन्थस्य नामधेयं कुतः शिव आख्याषष्टिः इति नास्ति इति आचार्याः तम् अपृच्छन्। रामभक्ताग्रगण्यानाम् आचार्याणां विवक्षाम् अवगम्य श्रीधरार्यः मया विरचितेन अनेन श्लोकेन शिवः सम्यक् स्तुतः। रामनाम तस्मै शिवाय अतीव मनोरञ्जकविषयः। तस्मात् रामनाममहत्त्वस्य कथं वक्तुं प्रभवामि इति उक्तवान्। एतत् वचनं श्रुत्वा आचार्याः आनन्दबाष्पयुक्ताः अभूवन्। शेङ्कोट्टै आवुडै अक्काळ् इति काचिद् आसीत्। तस्याः पतिः विवाहात् परं शीघ्रमेव दिवङ्गतः। वैधव्यजीवनस्य दुःखे बाह्यलोकेन निमज्जिता सा। तथापि तस्याः आत्मजिज्ञासा अवर्धत। एकदा श्रीधरार्यः तस्याः ग्रामम् आगतवान्। सा तं मार्गदर्शनार्थं शरणं गता। सः सामूहिकान् आक्षेपान् तिरस्कृत्य तस्यै अपि अद्वैतोपदेशं दत्त्वा तस्याः ज्ञानमार्गं दर्शितवान्। अक्काळ् अनेकानि अद्वैतपराणि गीतानि रचितवती। तत्र अनेकेषु गीतेषु श्रीधरवेङ्कटेशगुरुस्मरणं दृश्यते। तस्याः गीतानि वैराग्ययुक्तानि अद्वैतानुभवसिद्धानि सन्ति। सा कुट्रालपर्वतेषु मिथुनमासे अमावास्यायां तिथौ मुक्ताभूत्। श्रीधरार्यः साक्षात् शिवावतार इति तस्य भक्ताः मन्यन्ते। तस्य कारुण्यं, भक्तिः, श्रद्धायुक्तं जीवनं च अस्माकं मार्गदर्शनं करोति। नामसङ्कीर्तनस्य भगवद्भक्तेः च सुलभः मार्गः तेन प्रदर्शितः। श्रीमद्भागवते श्रीशुकमुनेः वचनं स्मृतौ आगच्छति।